राधे कृष्ण। ओम श्री गुरुभ्यो नमः। श्रीमन्नारायणीयम दशकम नंबर 53 तेनकासुर वतम ट्यून मोक्षा। आदित्य बाल्यं जगतां पदे त्वम् उपेत्य भौगण्डवयो मनोज्ञम् उपेक्ष्य वत्सावनमुत्सवेन प्रावर्तता गोगणपालनायाम् उपक्रमस्यानुगुणैव सेयम् मरुत्पुराधीश तव प्रवृत्तिः गोत्रापरित्राणकृतेव तीर्णः तदेव देवारपदास्तदायत् कथाभिरामेण समं वनान्ते वनश्रियं वीक्ष्य चरन् सुखेन श्रीदामनाम्नस्पसकस्य वाचा मोदादकाधेनुककाननं त्वम् उत्तालताली निवहे त्वतुक्त्या बलेन दूतेत बलेन दोर्भ्यां मृदुः करश्चाप्यपतत् पुरस्तात् फलोत्करो धेनुकधानवोऽपि समुद्यतो धेनुकपालनेऽहं कथं वदं दैनुकमद्य कुर्वे इतीव मत्वा ध्रुवमग्रजेन सुरौगयोद्धारमजीगणस्त्वम् तदीयभृत्यानपि जम्बुकत्वे उभागतानग्रजसंयुतस्त्वं जम्बूफलानीव तथा निरास्तः तालेषु केलन् भगवन् निरास्तः विनिघ्नदि त्वय्यत जम्बुकौगं स नामगत्वात् वरुणस्तदानीं भयाकुलो जम्बुकनामधेयं श्रुतिप्रसिद्धं व्यतितेति मन्ये तवावतारस्य फलं मुरारे सञ्जातमध्येति सुरैर्नुतस्त्वं सत्यं फलं जातमिहेतिहासी बालैः समं तालफलान्यभुक्ताः मधुद्रवशृन्धि बृहन्ति तानि फलानि मेधोबरबृन्दि भुक्त्वा दृप्तैश्च दृप्तैर्भवनं फलौघं वहद्भिरागाः खलु बालकैस्त्वम् हतो हतो धेनुक इत्युपेत्य बलान्यतद्भिर्मधुराणि लोकैः जयेति जीवेति नुदो विभो त्वं मरुत्पुराधीश्वर पाहि रोगात्। श्रीहरये नमः, श्रीहरये नमः, श्रीहरये नमः। सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द। राधे कृष्ण।